पुनः कीदृशी मञ्जूषा? अनवद्या, अनिन्द्य, अनिन्द्या मञ्जूषा. निन्दयितुं योग्या निन्द्य, न निन्द्य अनिन्द्य अनन्दनीया इत्यर्थः. यदि अस्मिन् ग्रन्थे दोषाः सन्ति तर्हि दोषाणां विद्यमानत्वात् अस्य ग्रन्थस्य निन्द्यता स्यात्, निन्द्यत्वं स्यात्. अत्र दोषाः न सन्ति इति ग्रन्थकारेणेव उच्यते. तस्य अभिमानः वर्तते नागेशस्य. अत्र अस्मिन् ग्रन्थे दोषाः न सन्ति, इदं ग्रन्थं परिपूर्णमेव इति तस्य विश्वासः. अतः उच्यते अनिन्द्य. अत्र निन्दनीयं किमपि नास्ति, दोषाः किमपि न सन्ति, अतः अनिन्दनीय. पुनः परमा लघुः, परमा लघुः, अत्यन्तं लघुः. लघुत्वं पूर्वमेव उक्तं. शब्दानाम् एव लघुत्वम्. अल्पैः शब्दैः अयं ग्रन्थः विरचितः इति ग्रन्थस्य लघुत्वम् इति. तत्र लघुः इति प्रयोगः लघ्वी मञ्जूषा इति वक्तव्यं ननु इति चेत् लघुशब्दः गुणवाचकः. गुणवाचकानां शब्दानां मृदु, लघु, गुरु इत्यादि गुणवाचकानां शब्दानां स्त्रीलिङ्गे बोधो गुणवचनात् इति सूत्रेण विकल्पेनैव ङीष् प्रत्ययः उच्यते. बोधो गुणवचनात् इति विकल्पेन ङीष् प्रत्ययः उच्यते. अतः अत्र ङीष् प्रत्ययाभावे लघुः इत्येव स्त्रीलिङ्गेऽपि रूपं. लघ्वी लघुः इति रूपद्वयं साधु. परम लघुः वैयाकरणसिद्धान्तमञ्जूषा विरच्यते इति. किं कृत्वा विरच्यते? नमस्कृत्य विरच्यते. नमस्कृत्य, नमस्कारं कृत्वा प्रणम्य विरच्यते. कं प्रणम्य? शिवं. शिवं नत्वा, शिवं नत्वा महेश्वरं नत्वा वैयाकरणसिद्धान्तमञ्जूषा विरच्यते इति. अत्र शिवस्य नमस्कारः अत्यन्तम् उचितः इति वक्तव्यं. प्रथमं तावत् विद्यालाभाय शिवस्य बहु उपकारः इत्युच्यते. विद्यामिच्छेत् महेश्वरात् इति. महेश्वरादेव, शिवादेव, परमेश्वरादेव विद्यालाभः. यद्यपि सरस्वती देवी विद्यायाः अधिदेवता, तथापि विद्यालाभः महेश्वरात् इत्येव उच्यते. अतः महेश्वरस्य नमस्कारः उचितः. किञ्च व्याकरणशास्त्रं समग्रं 14 माहेश्वरसूत्रादेव जातम्. अयुणरिलक एवं अयौच्छ इत्यादि 14 माहेश्वरसूत्राणि. कुतः माहेश्वरसूत्राणि इत्युच्यते? महेश्वरात् लब्धानि माहेश्वराणि, महेश्वरात् पाणिनिना लब्धानि सूत्राणि भवन्ति इति माहेश्वराणि सूत्राणि इत्युच्यते. नृत्तावसाने നടരാജരാജോ നനാദഠക്കാം നവപഞ്ചവാരം ഉദ്ധർത്തുകാമ സനകാദിസിദ്ധാൻ ഏതദ്വിമർശേ ശിവസൂത്രജാലം ഇത് നന്ദികേശ്വരകാരിക. നൃത്താവസാനെ നടരാജരാജോ നനാദഠക്കാം നവപഞ്ചവാരം ഉദ്ധർത്തുകാമ സനകാദിസിദ്ധാൻ ഏതദ്വിമർശേ ശിവസൂത്രജാലം. സനകാദിസിദ്ധാൻ ഉദ്ധർത്തുകാമः महेश्वरः ढक्कानादं कृतवान्. परन्तु तदानीं पाणिनिः तत्र आसीत्. पाणिनिः व्याकरणसिद्धान्तलाभार्थं तपश्चकार. तपः कुर्वन् पाणिनिः तत्र आसीत्. पाणिनेरपि श्रवणार्थं यद्यपि सनकादिदिव्यान् उद्धर्तुकामः ठक्कां ननाद, तथापि तत्र किमपि उद्देशः आसीत्. पाणिनेः श्रवणमपि उद्देशः आसीत्. पाणिनेः तु ते शब्दाः
ആയി ഊണ് ഋലക്ക് യവോങ് ഇത്യാദി വർണ്ണരൂപേണ പ്രകടിതാः ते शब्दाः केवलं ढक्कानादः तत्र वर्णाः न सन्ति ढक्कानाद एव तादृशनादः पाणिनेः कथं जातः अकार इकार उकारादि रूपेण जातः तत् अनादिसंज्ञार्थानि इत्युच्यते सिद्धान्तकौमुद्याम् इति माहेश्वराणि सूत्राणि अनादिसंज्ञार्थानि व्याकरणं लघुना उपायेन व्याकरणशास्त्रप्रवृत्त्यर्थं पाणिनिना प्रत्याहारः कृतः लघुना उपायेन व्याकरणशास्त्रप्रवृत्त्यर्थं पाणिनिना प्रत्याहारः कृतः अच् अण् इक् इत्यादि प्रत्याहारः कस्मात् निष्पादिताः माहेश्वरसूत्रेभ्यः एव प्रत्याहाराः निष्पादिताः तथा च प्रथमं माहेश्वरसूत्राणि तेभ्यः प्रत्याहारद्वारा सूत्राणि तेन उत्सर्गापवादन्यायेन उत्सर्गापवादः पश्चात् वक्ष्यते उत्सर्गापवादन्यायेन लघुना उपायेन व्याकरणशास्त्रं प्रवृत्तम् अत एव भाष्ये तावत् किमर्थं वर्णोपदेशः इति प्रश्ने जाते लघ्वर्थं च उपदिश्यते अपराणि तत्र वर्तन्ते लघ्वर्थं च उपदिश्यते लघुना उपायेन शास्त्रप्रवृत्त्यर्थं वर्तते अत एव पाणिनिनमस्कारे येन अक्षरसमाम्न्यायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इत्युच्यते येन पाणिनिना अक्षरसमाम्न्यायं महेश्वरात् अधिगम्य येन अक्षरसमाम्न्यायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं लौकिकानां वैदिकानां च शब्दानां व्याकरणं प्रोक्तं तस्मै पाणिनये नमः अत्रापि किं बोध्यते माहेश्वरसूत्रेभ्यः एव पाणिनेः व्याकरणं प्रवृत्तम् इति बोध्यते कृत्स्नव्याकरणं प्रोक्तं कथम् अधिगम्य महेश्वरात् माहेश्वराणि सूत्राणि अधिगम्य माहेश्वराणां सूत्राणां सहायादेव पाणिनिना सूत्रव्याकरणं कृतम् इति बोध्यते एवं च अयमपि व्याकरणग्रन्थः अयमपि परमलघुमञ्जूषापि व्याकरणग्रन्थः नागेशः महावैयाकरणः तेन च शिवस्य नमस्कारः अत्यन्तम् उचितः अन्यदपि तत्र वर्तते शिव इति नागेशस्य पितुः नाम शिवभट्टः इति पूर्वमेव उक्तं तस्य ग्रन्थेषु मङ्गलश्लोकेषु सर्वत्रापि शिवनमस्कारः दृश्यते तथा च अत्रापि शिवं नत्वा इत्यनेन स्वपितरं शिवभट्टं नत्वा इत्यर्थस्यापि प्रतीतिः वर्तते एवं च वैयाकरणानाम् इष्टदेवता शिवः नागेशस्य पिता शिवः उभयोरपि नमस्कारः भवति शिवं नत्वा इत्यनेन शिवं नत्वा हि नागेशः केन विरच्यते किं विरच्यते वैयाकरणसिद्धान्तमञ्जूषा कीदृशी मञ्जूषा अनिन्द्या परमा लघुः एषा अनिन्द्या परमा लघुः एषा वैयाकरणसिद्धान्तमञ्जूषा विरच्यते शिवं नत्वा विरच्यते केन विरच्यते नागेशेन विरच्यते नागेशेन इति स्पष्टमेव उक्तम् अतः कः अस्य ग्रन्थकारः इति विषये अस्माकं संशयः एव नास्ति नागेश एव ग्रन्थकारः नागेशेन विरच्यते परन्तु तत्र अयं संशयः स्यात् नागेशेन विरच्यते इति नागेशः स्वनाम वदति आत्मनाम गुरोर्नाम नामादिकृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठावत्यकलत्रयोः इति स्मृतिः वर्तते आत्मनाम गुरोर्नाम नामादिकृपणस्य च
ശ്രേയസ്കാമോ ന ഗൃഹ്ണീയാത് ജ്യേഷ്ഠാവത്യ കളത്രയോः ഇതി. തഥാ ച സ്വനാമഗ്രഹണം ശ്രേയഃ പ്രതിബധ്നാതി. സ്വനാമകരണം, സ്വനാമഗ്രഹണം, സ്വനാമോച്ചാരണം ശ്രേയഃ പ്രതിബധ്നാതി. തഥാ ച നാഗേശേന കഥം നാഗേശേന ഇതി സ്വനാമ ഗൃഹീതം ഇതി ചേത് ന ഗൃഹ്ണീയാത് ഇത്യസ്യ ന ഉച്ചാരയേത് ഇത്യവർത്ഥഃ. ന ഗൃഹ്ണീയാത് ന ഉച്ചാരയേത് പരസ്യ ശ്രവണാർത്ഥം സ്വനാമ ന ഉച്ചാരയേത്. തത്ര ഗ്രന്ഥേഷു ശ്രൂയത്തെ അഹം ഭീമഃ അഹമിതി ന വദതി കിന്തു ഭീമഃ ഇത്യവ വദതി. ധീരോദ്ധതः ഭവതി ഭീമः अतः भीमः इत्युच्यते. तादृश अहङ्कारपूर्वकं स्वनामकथनमेव अत्र ग्रहणशब्देन उच्यते. ग्रन्थादौ लेखने दोषः नास्ति, आत्मनामलेखने दोषः नास्ति. न केवलं दोषः नास्ति इत्येव, आत्मनामकथन आत्मनामलेखनं नास्ति तर्हि कः अस्य ग्रन्थस्य कर्ता इत्यत्र संशयः स्यात्. अपरे केऽपि अयं मम ग्रन्थः इति वदेत्, अन्यस्यापि स्यात् अयं ग्रन्थः, इदम् अस्यैव ग्रन्थः, अयं ग्रन्थः, इयं मञ्जूषा अस्यैव ग्रन्थः इति बोधनार्थं नामकरणम् आवश्यकं. किञ्च अन्यदपि वर्तते. ग्रन्थस्य आदौ नामकरणेन सर्वेपि नागेशेन लिखिता परमलघुमञ्जूषा इति रीत्या नागेशं स्मरेत्. एतावत् कालं एषा परमलघुमञ्जूषा वर्तते तावत्कालं नागेशस्य स्मरणं स्यात्. यावत् कालं स्मरणं वर्तते तावत्कालं तस्य श्रेयः वर्तते, कीर्तिः वर्तते. तथा च नागेशस्य कीर्तिवर्धनमपि कस्य प्रयोजनं? नामलेखनस्य प्रयोजनम्. एवञ्च ग्रन्थादौ नामलेखनं श्रेयः न प्रतिबध्नाति, अपि तु श्रेयस्करमेव भवति इति. एवं नागेशेन शिवं नत्वा परमलघुमञ्जूषा विरच्यते इति मङ्गलश्लोकेन उच्यते. अत्र इदमपि वक्तव्यं. मङ्गलश्लोके तावत् मङ्गलश्लोके अनुबन्धचतुष्टयं वक्तव्यम् इति निर्बन्धः वर्तते. अधिकारी तत्र सम्बन्धश्च अधिकारी च विषयश्च प्रयोजनं. सम्बन्धश्च अधिकारी च विषयश्च प्रयोजनं. विनानुबन्धं ग्रन्थादौ मङ्गलं न प्रशस्यते इति. मङ्गलं न प्रशस्यते, मङ्गलस्य प्राशस्त्यं न स्यात्. किं विना? अनुबन्धचतुष्टयं विना. अनुबन्धचतुष्टयं विना मङ्गलं न प्रशस्यते. अतः ग्रन्थस्य आरम्भे अनुबन्धचतुष्टयं वक्तव्यम्. अनुबन्धचतुष्टयं विषयः, सम्बन्धः, प्रयोजनम्, अधिकारी चेति अनुबन्धचतुष्टयं. विषयः, सम्बन्धः, प्रयोजनम्, अधिकारी चेति. अत्र च परमलघुमञ्जूषायां विषयः वैयाकरणसिद्धान्ताः. वैयाकरणसिद्धान्तमञ्जूषा इत्युच्यते. तथा च अत्र विषयः वैयाकरणसिद्धान्ताः. प्रयोजनं वैयाकरणसिद्धान्तानां ज्ञानम्. अधिकारी वैयाकरणसिद्धान्तजिज्ञासुः. सम्बन्धः प्रतिपाद्यप्रतिपादकभावः अथवा साध्यसाधनभावः. कथं साध्यसाधनभावः? प्रतिपाद्यप्रतिपादनभावः. वैयाकरणसिद्धान्ताः विषयस्य ग्रन्थेन सह सम्बन्धः एव उच्यते. विषयस्य ग्रन्थेन सह सम्बन्धः. ग्रन्थः वैयाकरणसिद्धान्तमञ्जूषा, विषयः वैयाकरणसिद्धान्ताः. तयोः सम्बन्धः अनेन ग्रन्थेन
वैयाकरणसिद्धान्ताः प्रतिपाद्यन्ते इति प्रतिपाद्यप्रतिपादक भावः। साध्यं वैयाकरणसिद्धान्ताः, साधनं ग्रन्थः, तथा च साध्यसाधनभावोऽपि तत्र सम्बन्धः भवति। एवं च अस्मिन् मङ्गलश्लोके साधनचतुष्टयं सम्यक् घटितं भवति इत्येतावदुक्त्वा मङ्गलविचारः समापयति। अथ मङ्गलानन्तरं स्फोटविचारः आरभ्यते। तत्र स्फोटविचारः अतीव प्राधान्येन पश्चात् एकस्मिन् अध्याये वक्ष्यते। अत्र तु स्फोटविभागः एव क्रियते। किमर्थम् एषः स्फोटविभागः इति चेत् तत्र स्फोटविचारादनन्तरं शक्तिविचारः भवति। वैयाकरणानां नित्यः शब्दः, शब्दस्य नित्यत्वं तु स्फोटादेव जायते। विद्यमान उच्चारितानां वर्णानां नित्यत्वं नास्ति। एकवर्णम् उच्चार्य द्वितीय उच्चारणवेलायां प्रथमस्य वर्णस्य नाशः भवति। एवञ्च गौः इति उच्चार्यते तर्हि गकारोच्चारणानन्तरम् औकारोच्चारणवेलायां गकारस्य नाशः, विसर्गोच्चारणवेलायाम् औकारस्य नाशः। एवं च वर्णानाम् उत्तरोत्तरवर्णोच्चारणे प्रथमवर्णानां नाशात् ध्वनेः नित्यत्वं नास्ति। ध्वनिसमुदायस्य वाचकत्वमस्तु इति चेत् समुदायः एव तत्र नास्ति। कुतः समुदायः? एकैकस्य वर्णस्य नाशे सति तत्र समुदाये एव नास्ति। अतः समुदायस्य शब्दत्वं नित्यत्वं तदपि वक्तुं न शक्यते। एवञ्च वैयाकरणानां शब्दनित्यत्वं च स्फोटस्य अङ्गीकारेणैव भवति। तत्र वाक्ये एव शक्तिग्रहः, वाक्यस्फोटस्यैव प्रामुख्यम् इति पश्चात् वक्ष्यते। वाक्यस्फोटस्यैव अखण्डवाक्यस्फोटस्यैव मुख्यत्वं, वाक्यादेव अर्थबोधः इत्यादि वक्ष्यते शक्तिप्रकरणे। अत्रैव वक्ष्यते, स्फोटप्रकरणे एव वक्ष्यते। तदर्थं प्रथमं स्फोटस्य भेदाः उच्यन्ते। तत्र वर्णपदवाक्यभेदेन स्फोटः त्रिधा। इदं तत्र ग्रन्थे वर्तते। वर्णपदवाक्यभेदेन स्फोटः त्रिधा। इदानीं किञ्चित् अपरं कार्यं वक्तव्यम्। अत्र हि स्फोटमधिकृत्य विचारः क्रियते। स्फोटो नाम कः? केन प्रथमं स्फोटमधिकृत्य निर्णयः कृतः इति विचारणीयं वर्तते। तदनन्तरं पुस्तकं पाठयामि। अत्र स्फोट इत्यस्य स्फुटत्यस्मात् इति स्फोटः इति व्युत्पत्तिः वक्तुं शक्यते। स्फुटति अस्मात् इति स्फोटः इति व्युत्पत्तिः वक्तुं शक्यते। स्फुटति, किं स्फुटति? अर्थः स्फुटति। स्फुटति अस्मात् अर्थः इति स्फोटः। वैयाकरणानां शब्दनित्यत्वम् इति पूर्वमेव उक्तं। तथा च शब्दाः न जायन्ते, किन्तु शब्दाः अभिव्यञ्ज्यते एव। अभिव्यञ्ज्यन्ते शब्दाः, अभिव्यक्तिः भवति। अत्र पुस्तकं वर्तते। यदि अत्र प्रकाशः नास्ति तर्हि पुस्तकं द्रष्टुं न शक्यते। प्रकाशः आनीते तु पुस्तकं द्रष्टुं शक्यते। प्रकाशः न पुस्तकस्य हेतुः। प्रकाशेन न पुस्तकम् आनीतं, पुस्तकम् अत्रैव आसीत्। तस्य प्रकाशनमेव प्रकाशेन दीपेन कृतं। तद्वत् शब्दानां व्यञ्जनं, शब्दानां
स्फोटेन व्यञ्जकत्वमेव क्रियते। स्फोटः शब्दम् अभिव्यञ्जयति, तस्मात् शब्दात् अर्थबोधः न तु ध्वनेः अर्थबोधः। साधारणजनानां यद्यपि वर्णेभ्यः पदेभ्यः वाक्येभ्यश्च अर्थबोधः, तथापि वैयाकरणानां मते स्फोटादेव अर्थबोधः। अतः स्फोटः अर्थम् अभिव्यञ्जयति, स्फुटति अस्मात् अर्थ इति स्फोटः। अथवा स्फुट्यते इति स्फोटः। स्फुट्यते वर्णैः स्फुट्यते, वर्णैः यद् स्फुट्यते तद् स्फोटः। वर्णैः वर्णाः उच्चार्यन्ते केनचित् पुरुषेण खडः इत्युच्यते। इदं सर्वम् अपरस्मिन् षोडशसिद्धान्ते वर्तते, आवर्तनं स्यात्। अत्र च केनचित् मनुष्येण खडः इत्युक्तम्। श्रोत्रेन्द्रियस्य तत्र गत्वा शब्दग्राहकत्वं नास्ति। अचेतनं भवति, जडं भवति श्रोत्रेन्द्रियः, तस्य तत्र गत्वा शब्दग्रहणं नास्ति। अतः आकाश एव शब्दः, आकाशे शब्दः वर्तते, शब्दगुणकम् आकाशम्, आकाशे एव शब्दः इति भाष्यकारेण उक्तम्। अत्र आकाशः वर्तते, श्रोत्रेऽपि आकाशः वर्तते, हृदयेऽपि आकाशः वर्तते। हृदयदेशे सर्वेऽपि शब्दाः सूक्ष्मरूपेण वर्तन्ते। यथा ब्रह्म सर्वत्र वर्तते, ब्रह्म सर्वत्र वर्तते, उपाधिभेदेन भिन्नं भिन्नं भवति, तद्वत् सर्वेऽपि शब्दाः हृदयाकाशे वर्तन्ते, शब्दाः वर्तन्ते, अर्थाः वर्तन्ते। यदि शक्तिग्रहणम् अस्माकम् अस्ति तर्हि शब्देभ्यः अर्थस्य बोधः स्यात्। शब्दाः वर्तन्ते, अर्थाः अपि वर्तन्ते, यदि शक्तिग्रहणं नास्ति तर्हि बोधो न स्यात्। यस्य शक्तिग्रहणम् अस्ति तस्य खडः इति शब्दे श्रूते, खडशब्दे श्रूते, सः कर्णविवरद्वारा हृदयाकाशं गत्वा स्फोटम् अभिव्यञ्जयति। एवं स्फोटे अभिव्यक्ते खडः इति अनेन उच्चारितं। खडशब्दः कम्बुग्रीवादिमान् पदार्थः इति अस्माकं बोधः जायते इति स्फुट्यते वर्णैः, वैखरीरूपैः वर्णैः स्फुट्यते। परापश्यन्ति मध्यमा वैखरी इत्यादयः अनन्तरं वक्ष्यामि। अत्र अनन्तरे अन्यस्मिन् स्फोटप्रकरणे वर्तते। एवं स्फुट्यते इति स्फोटः, स्फुटति अस्मादिति स्फोटः इति द्विप्रकारेण स्फोटशब्दस्य व्युत्पत्तिः वक्तुं शक्यते। तत्र केन अयं सिद्धान्तः पूर्वम् उपस्थापितः? स्फोटसिद्धान्तः, स्फोटो नाम पदार्थः, ध्वनिः न बोधकः, स्फोट एव बोधकः, ध्वनिः बाह्यः, स्फोटः आन्तरिकः इत्यादि प्रथमं केन उक्तम् इति चेत् तत्र प्रमाणं किमपि नास्ति। केनापि उक्तं स्यात्। स्फोटवादः इति ग्रन्थः वर्तते, स्फोटप्रकाशः इति ग्रन्थः वर्तते। तत्र स्फोटायनः, स्फोटमयनं यस्य सः स्फोटायनः इति, स्फोटायनः अस्य स्फोटसिद्धान्तस्य प्रवक्ता इति ऐतिह्यमेव वर्तते। स्फोटायनमधिकृत्य पाणिनिना स्फोटायनस्य नाम निर्दिश्यते इत्येतदेव वयं जानीमः। एवं केषाञ्चित् मते ऐतिह्यं तत्र वर्तते स्फोटायनः इति। पुनः भाष्यकारात् पूर्वं व्याडिः नाम आचार्यः आसीत्। तत्र सहस्रसङ्ख्याख्यः, सहस्रश्लोकाख्यः तस्य व्याडिनः ग्रन्थः आसीत् इति भाष्ये वर्णितं वर्तते। भाष्यकारेण दृष्टं, भाष्यकारेण तस्य ग्रन्थः दृष्टः, कय्यडेनापि दृष्टम् इति मन्ये। तदनन्तरं सः ग्रन्थः नास्त्येव।
തേന നിത്യഃ ശബ്ദഃ ശബ്ദസ്യ നിത്യത്വം അനിത്യത്വം വാ ഇതി തസ്യ ഗ്രന്ഥേ പ്രതിപാദിതം വർത്തते. വ്യാടിനഃ ഗ്രന്ഥേ ശബ്ദസ്യ നിത്യത്വം വാ അനിത്യത്വം വാ ഇതി പ്രതിപാദിതം വർത്തते. ഇത് കയ്യടേന ഉക്തം, ഭാഷ്യകാരേണ അപി ഉക്തം. तत्र यदि शब्दस्य नित्यत्वम् अस्ति इति वक्तव्यं तर्हि स्फोटसिद्धान्तः तदानीम् आसीत् इति वक्तव्यं. स्फोटं विना शब्दस्य नित्यत्वं वक्तुं नैव शक्यते. ध्वनीनां कथमपि नित्यत्वं न स्यात्. अतः स्फोटसिद्धान्तः व्याडिनः कालेपि आसीत् इति वक्तुं शक्यते इति ऊह्यते इति. वस्तुतः इदानीं स्फोटसिद्धान्तस्य बीजावापः भाष्ये एव द्रष्टुं शक्यते इति वक्तव्यं. भाष्ये तावत् पस्पशानिके लौकिकेषु शब्देषु गौः अश्वः अस्ति इत्याद्युक्ते अथ गौरित्यत्र कः शब्दः इति जिज्ञासा जाता. गौरित्यत्र कः शब्दः? तत्र द्रव्य गुण क्रियादीनां शब्दत्वं निरस्यते. द्रव्य गुण क्रियादीनां शब्दत्वं निरस्य येन उच्चारितेन सास्नालाङ्गूलककुतखुरविषाणिनां संप्रत्ययो भवति सः शब्दः इति सिद्धान्तः उक्तः. वैयाकरणानाम् अयं सिद्धान्तः. येन उच्चारितेन सास्नालाङ्गूलककुतखुरविषाणिनां संप्रत्ययो भवति सम्यक् बोधो भवति सः शब्दः. येन उच्चारितेन येन केनापि गौः इति उच्चारितः. तेन उच्चारितेन सास्नालाङ्गूलादिमतः पदार्थस्य गोः बोधः भवति, सम्यक् बोधः भवति सः शब्दः इति. एवं श्रुतेपि कः शब्दः इत्यत्र व्यक्तता नास्ति. येन उच्चारितेन गौः इति उच्चारितेन सास्नालाङ्गूलककुतखुरविषाणिनां संप्रत्ययः भवति. गौः इति येन केनापि उच्चारितः. अस्माकं गोः पदार्थस्य बोधोऽपि जायते. एवञ्च तत्र कुत्र स्फोटः इति चेत् लौकिकानां दृष्ट्या यद्यपि गौः इति गकारोत्तर औकारोत्तर विसर्गेण गोः बोधः जायते, तथापि तत्र स्फोटस्य बीजावापकृतः इत्यत्र प्रमाणं तु उद्योतकृतं व्याख्यानमेव. उद्योते तावत् येन उच्चारितेन इति शब्दं गृहीत्वा उच्चारितेन कण्ठताल्वादिषु अवयवेषु वायुसङ्घट्टनेन अभिव्यक्तेन येन इत्युक्तम्. उच्चारितेन इति शब्दस्य न वर्णेन, उच्चारितेन इत्यस्य शरीरावयवेषु कण्ठताल्वादिषु स्थानेषु वायुअभिघातेन अभिव्यक्तेन येन उच्चारितेन इत्यस्य येन अभिव्यक्तेन इत्यर्थः. शब्दानाम् उत्पत्तिः आत्माबुद्ध्या समेत्यर्थान् इत्यादि पश्चात् वक्ष्यते. स्फोटप्रकरणे वक्ष्यते. अस्माकम् इच्छा जायते, अयं खडपदार्थः, अन्यं प्रति खडपदार्थं बोधयितुम् इच्छा जायते. तादृश इच्छया अस्माभिः शब्दः प्रयुज्यते. तत्र नाभिप्रदेशात् आरभ्य मूर्धपर्यन्तं वायुः गच्छति. ततः वायुः प्रतिनिवर्तते. एवं प्रतिनिवर्तनसमये तत्र तत्र वायुनः सङ्घट्टनं जायते. अतएव तालव्यः, कण्ठ्यः, ओष्ठ्यः इत्यादि उच्यते. तेन वायुसङ्घट्टनेन शब्दः अभिव्यक्तः भवति. अस्माकं हृदये अभिव्यक्तः भवति. हृदये अभिव्यक्तेन शब्देन किं जायते? पदार्थबोधः जायते. तथा च वस्तुतः न तेन उच्चारितेन ध्वनिना अस्माकं बोधः न जायते, किन्तु तेन शब्देन केन ध्वनिना अन्तस्थः स्फोटः अभिव्यक्तः भवति. यदा प्रकाशेन पुस्तकम् अभिव्यक्तं भवति तद्वत् उच्चारितेन शब्देन स्फोटः अभिव्यक्तः भवति. स्फोटे अभिव्यक्ते अस्माकं खडपदार्थस्य ज्ञानं च जायते.
एवञ्च स्फोटादेव पदार्थस्य ज्ञानं जायते इति अस्मात् प्रकरणात् भाष्यस्थात् प्रकरणात् ज्ञायते। पुनरपि पूर्वोक्तरीत्या आकाशदेशशब्दः इति ऐवुण्णसूत्रे उक्तं। तत्र एकं च पुनराकाशम् इत्यपि उक्तम्। एवञ्च शब्दस्य एकत्वमपि वर्तते, स्फोटस्य एकत्वं नित्यत्वं च वर्तते इति एकं च पुनराकाशम् इत्यनेन सिद्धम्। पुनरपि तपरसूत्रे भाष्ये स्फोटः शब्दः ध्वनिः शब्दगुणः इत्युक्तम्। स्फोटस्य बोधकमेव भवति अथवा स्फोटस्य अभिव्यक्तिसाधनमेव भवति ध्वनिः इति ध्वनिः शब्दगुणः। शब्दशब्देन स्फोट एव गृह्यते। शब्दशब्दवाच्यकः इति प्रश्ने स्फोटः इत्येव तत्र समाधानम् उच्यते। एवं बहुप्रकारेण वक्तुं शक्यते। स्फोटः स्फोटसिद्धान्तः न भाष्यकारेण स्फोटसिद्धान्तः न आविष्कृतः, तत्तु वाक्यपदीयकारेण एव आविष्कृतः। स्फोटसिद्धान्तः अस्ति इत्यत्र निदर्शनं भवति एवंविध भाष्यपङ्क्तिः इति। तदनन्तरं वाक्यपदीयकारेण अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इत्यनेन इति भागेन तस्य प्रथमश्लोकः मङ्गलश्लोकः। अनादिनिधनं ब्रह्म शब्दतत्त्वं, शब्दतत्त्वम् अनादिनिधनम्, अनादिनिधनम् आद्यन्तरहितम्, आद्यन्तरहितम् इत्यनेन नित्यत्वं सिद्धम्। नित्यं ब्रह्म शब्दतत्त्वं यद् अक्षरम्, अक्षरं न क्षरतीति अक्षरं न विनाशं प्राप्नोति इति अक्षरम्। एवम् अक्षरं ब्रह्म भवति शब्दतत्त्वं। शब्दतत्त्वमेव अक्षरं ब्रह्म, अनादिनिधनम् आद्यन्तविहीनं ब्रह्म भवति। शब्दतत्त्वं यदक्षरम् अर्थभावेन विवर्तते, अर्थभावेन विवर्तते। यदा जगति सर्वेपि पदार्थाः ब्रह्मणः विवर्तरूपाः, विवर्तरूपाः परिणाम इति न उच्यते, विवर्तरूपा एव। विवर्तः इत्युक्तौ यदा ज्ञानं जायते तदा सर्वेपि पदार्थाः ब्रह्म एवेति बोधः भवति। अतः विवर्त इत्युच्यते। विवर्तस्य को विशेषः इति चेत् पूर्वावस्थां प्रापयितुं शक्यते, परिणामे तु पूर्वार्थां पूर्ववस्तुतां प्रापयितुं न शक्नोति। दधि भवति पयः, पयः दधि भवति, तत्र दधि पुनः पयः कर्तुं न शक्यते, तत्र परिणामः। इदं जगत् ब्रह्मणः विवर्तः, विवर्तत्वे तु यदा अस्माकं ब्रह्मज्ञानं जायते तदानीं वयं किं भवामः, ब्रह्म एव भवामः, ब्रह्मज्ञः ब्रह्म एव भवति इत्युच्यते। एवञ्च नित्यत्वम् अस्य विवर्तः भवति। एवं किमुक्तं, लौकिकाः पदार्थाः यथा ब्रह्मणः विवर्तभूताः तद्वत् सर्वेपि अर्थाः अस्य शब्दस्य, शब्दरूपस्य ब्रह्मणः विवर्तभूताः। तादृशशब्दः यदि शब्दस्य विवर्तं भवति, विवर्तः भवति अर्थः, सर्वेपि अर्थाः शब्दस्य विवर्तभूताः भवन्ति, तर्हि तादृशशब्दः स्फोट एव भवितुम् अर्हति इति तदप्रभृति वाक्यपदीये सर्वत्र स्फोटस्य एकत्वं नित्यत्वम् इत्यादयः वर्णिताः दृश्यन्ते। तादृशम् एवञ्च आन्तरिकः अस्माकम् आन्तरिकः शब्दः भवति स्फोटः। तं स्फोटम् अधिकृत्य प्रथमम् अत्र स्फोटस्य भेदाः उच्यन्ते। वर्णपदवाक्येन स्फोटः त्रिविधः इति। वर्णस्फोटः, पदस्फोटः,
वाक्यस्फोटः इति प्रथमं त्रिविधः स्फोटः। वर्णशब्दस्य अर्थभेदः वर्तते, तत्पश्चात् वक्ष्यामि। वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः इति त्रिविधः स्फोटः। तत्रापि जातिव्यक्तिभेदेन षोडः। अत्र धा इति त्रिधा इत्यत्र धा प्रत्ययः प्रकारवाची, धा प्रत्ययः प्रकारार्थकः, तथा धा स्फोटः त्रिप्रकारेण वर्तते इत्यर्थः। स्फोटः त्रिधा इत्यस्य स्फोटः त्रिप्रकारेण वर्तते। वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः इति त्रिप्रकारेण वर्तते। पुनः तत्र तेषां त्रिविधानां स्फोटानामपि पुनः भेदः जातिव्यक्तिभेदेन। पुनः जाति वर्णपदवाक्येषु त्रिष्वपि प्रत्येकं जातिस्फोटः व्यक्तिस्फोटः इति वर्तते। त्रिष्वपि भेदेषु प्रत्येकं जातिस्फोटः व्यक्तिस्फोटः। तथा च वर्णजातिस्फोटः वर्णव्यक्तिस्फोटः, पदजातिस्फोटः पदव्यक्तिस्फोटः, वाक्यजातिस्फोटः वाक्यव्यक्तिस्फोटः इति षोडः भवति। षड्विधः भवति स्फोटः। प्रथमं त्रिविधः, त्रिविधं पुनः द्विविधः, एवं च आहत्य षड्भेदाः स्फोटस्य। पुनरपि तत्रापि अखण्डपदस्फोटो अखण्डवाक्यस्फोटश्चेति सङ्कलनया अष्टौ भेदाः, अष्टौ स्फोटाः। कथम्? अखण्डपदस्फोटः अखण्डवाक्यस्फोटः। अखण्डपदस्फोटः इत्युक्तौ खडः इति पदं, तत्र खड इति प्रकृतिः, सु इति प्रत्ययः इत्यादिकं नास्ति, अखण्डमेव भवति पदं। सखण्डः इति यदि उच्यते तर्हि खडशब्दात् सुप्रत्यये रुत्वे विसर्गे च खडः इति रूपम् इति अस्माभिः प्रक्रिया निष्पाद्यते। तदानीं तस्य सखण्डत्वं भवति। तत्र भागद्वयं वर्तते, प्रकृतिः प्रत्ययः इति। इदानीम् उच्यते अखण्डपदस्फोटः। खडः इत्युच्यते, गौः इत्युच्यते, पडः इत्युच्यते, आकाश इत्युच्यते, अखण्डः एव भवति। तदनन्तरम् अखण्डवाक्यस्फोटः। अखण्डवाक्यस्फोटः गाम् आनय, गां बधान, खडम् आनय, देवदत्तः ग्रामं गच्छति, देवदत्तः तण्डुलं भजति इत्यादि वाक्यानि अखण्डानि भवन्ति। देवदत्तः तण्डुलं भजति, देवदत्तः इति एकं पदं, तण्डुलमिति द्वितीयं पदं, भजति इति तृतीयं पदं, तण्डुलं कर्म, भजति इति क्रिया, देवदत्तः इति कर्ता इत्यादि रूपेण किं नास्ति, पदानि तत्र न वर्तन्ते, वाक्ये पदानि न वर्तन्ते। तदानीमेव अखण्डवाक्यस्फोटः। पदेषु अवयवः अपि न वर्तन्ते इति अखण्डः पदस्फोटः। वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन इत्युक्तं वाक्यपदीयकारेण। वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन। देवदत्तः ग्रामं गच्छति इत्युच्यते। तस्मिन् वाक्ये अखण्ड एव बोधः। तस्मिन् अखण्डबोधे देवदत्तः ग्रामं गच्छति इत्यादि पदानि न विद्यन्ते। पदेषु अवयवाचन, पदेषु अवयवाः प्रकृतिप्रत्ययरूपेण अवयवाः पूर्वमेव उक्तम्। एवञ्च वाक्येषु पदानि न सन्ति, पदेषु प्रकृतिप्रत्ययाः न सन्ति, किञ्च तत्र उक्तं वर्णेषु अवयवा च न इति। वर्णेषु अवयवाः तद् अन्यदेव भवति। तत्र ऐ इति एकः वर्णः, औ इति अपरः वर्णः। कुत्र ऐकारः भवति, कुत्र औकारः भवति? कृष्ण एकत्वम् इति स्थिते वृद्धौ कृष्णैकत्वम्।
गङ्गा ओखः इति स्थिते वृद्धिरेचि इति वृद्धौ गङ्गौखः इति। एवञ्च तत्र ऐकारः कस्मात् जातः? आकार ऐकारयोः, आकार एकारयोः संयुक्तं भवति ऐकारः। तद्वत् आकार ओकारयोः सन्धौ कृतायां भवति औकारः। एवञ्च तत्र वर्णद्वयं वर्तते। एकारे अकारो वर्तते, एकारोऽपि वर्तते। औकारे अकारो वर्तते, ओकारोऽपि वर्तते। तादृशविभागोऽपि नास्ति इत्यर्थः। तादृशविभागः नास्ति। ये इति ऐ इति एको वर्णः, औ इति एको वर्णः। वर्णेषु अवयवाः न सन्ति। वर्णेषु अवयवाः न सन्ति। पदेषु प्रकृतिप्रत्ययविभागः नास्ति। वाक्येषु पदानि न सन्ति इति केन उच्यते? अखण्डवाक्यस्फोट इत्यनेन उच्यते। वैयाकरणानाम् अखण्डवाक्यस्फोट एव मुख्यः इति प्रतिपादयिष्यते। इदानीं किम् आयातं? प्रथमं तावत् वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः इति स्फोटः त्रिविधः। तत्रापि जातिभेदेन, जाति व्यक्ति इति भेदेन वर्णजातिस्फोटः, वर्णव्यक्तिस्फोटः, पदजातिस्फोटः, पदव्यक्तिस्फोटः, वाक्यजातिस्फोटः, वाक्यव्यक्तिस्फोटः इति षड्विधः भवति स्फोटः। अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः इत्यनेन सङ्कलनया अष्टौ भवन्ति स्फोटाः इत्युक्तं भवति। एतत् सर्वं पश्चात् स्पष्टं भविष्यति अन्यस्मिन् प्रकरणे। अथ इदानीं अष्टौ स्फोटाः उक्ताः। तत्र उच्यते तत्र वाक्यस्फोटो मुख्यः, तस्यैव लोके अर्थबोधकत्वात् तेनैव अर्थपरिसमाप्तिश्चेति। तत्र वाक्यस्फोटो मुख्यः, तस्यैव अर्थबोधकत्वात् तेनैव वाक्यस्य अर्थसमाप्तेः इति। अर्थसमाप्तेः अत्र इत्यस्य तत्र इत्यस्य उक्तेषु अष्टविधेषु स्फोटेषु इत्यर्थः। तत्र उक्तेषु अष्टविधेषु स्फोटेषु अष्टानां स्फोटानां मध्ये वाक्यस्फोटस्य मुख्यत्वं। तत्रापि अखण्डवाक्यस्फोटस्य इत्यस्तु। अखण्डवाक्यस्फोटस्य मुख्यत्वं भवति। कुतः? लोकानां तदेव तस्मादेव अर्थबोधात्, तस्यैव अर्थबोधकत्वात्, तस्यैव वाक्यस्फोटस्यैव अर्थबोधकत्वात्। कुत्र? लोके। लोके तस्यैव अर्थबोधकत्वात्। लोकानां, लौकिकानां जनानां तस्मादेव अर्थबोधः, वाक्यादेव अर्थबोधः। अत्र उच्यते शक्तिग्रहः, प्रथमं शक्तिग्रहः, तदनन्तरम् अर्थबोधः। शक्तिग्रहणं लौकिकानां जनानां वाक्यादेव भवति। कुतः वाक्यादेव भवति इति चेत् वृत्तव्यवहारेण एव शक्तिग्रहः भवति। यद्यपि शक्तिग्रहणं व्याकरणोपमान इत्यादि उच्यते, तथापि साधारणानां जनानां शक्तिग्रहः वृत्तव्यवहारादेव भवति। वृत्तव्यवहारः तत्र द्वौ वृत्तौ, प्रयोजकवृत्तः, प्रयोज्यवृत्तश्च। यः पुरुषः यं कमपि प्रयोजयति, प्रेरयति, कर्म कर्तुं प्रेरयति, सः प्रयोजकवृत्तः। यः तदनुसारं कर्म करोति सः प्रयोज्यवृत्तः। गामानय इति केनचित् उच्यते, गामानय इति केनचित् उच्यते, सः प्रयोजकवृत्तः।
തേന ഗാമാനയ ഇത്യുക്തൗ അപരഃ ഗാം ആനയതി സഹ പ്രയോജ്യ വൃദ്ധഃ തഥാ ച പ്രയോജകവൃദ്ധസ്യ വാക്യാനുസാരേണ പ്രയോജ്യവൃദ്ധഃ ഗാം ആനയതി. ഏതദ്ദൃഷ്ട്വാ ഗാമാനയ ഇതി വാക്യം ശൃണോതി ഗവാനേനം ച പശ്യതി. ഏതത് വാക്യം ശ്രുത്വാ ഗവാനേനം ച ദൃഷ്ട്വാ ജനാനാം അർത്ഥബോധः ഭവതി. ബാലാനാം അർത്ഥബോധः ഭവതി ഇതി തത്ര ഉച്യത്തെ. ബാലശബ്ദേന ച അജ്ഞാനാം സർവേഷാമപി ഗ്രഹണം ഭവതി. एवं च जनानाम् अर्थबोधः भवति. अनेन ये शासनालाङ्गूलादिवान् अयं पदार्थः अस्य अनेनमेव अनेन प्रेरितम् इति वाक्यादेव अर्थबोधः. कुतः वाक्यादेव अर्थबोधः? अत्र गोरूपः पदार्थः वर्तते. तत्र पदार्थबोधः स्यात्. तदानीं कुतः वाक्यादेव अर्थबोधः इत्युच्यते? तर्हि गामानय इत्युक्तौ तत्र पदद्वयं वर्तते. गाम् इति पदं वर्तते, आनय इति पदं वर्तते. आनय इति क्रिया, गाम् इति कर्मकारकम्. इति बोधः साधारणजनानां नास्ति. देवदत्तः तण्डुलं भजति. देवदत्तः कर्ता भवति. प्रथम एकवचनं भवति. तत्र देवदत्तः इति प्रकृतिः. तण्डुलं भजति. तण्डुल इति कर्म भवति. बहु वक्तव्यं वर्तते. तण्डुल इति कर्म भवति, भजति इति क्रिया भवति. तण्डुलं देवदत्तः भजति इति पदत्रयं तत्र वर्तते इत्यादि बोधः कस्य नास्ति? साधारणजनानां नास्ति इत्येव अर्थः. तत्र पदाद् न शक्तिग्रहः, वाक्यादेव शक्तिग्रहः इत्युक्तौ वाक्यं शृणोति, तदनुसारेण कार्यं पश्यति. तत्र पदानि सन्ति वा न वा इति विचारः न क्रियते. कति पदानि सन्ति इति विचारः न क्रियते. तत्र प्रकृतिः अस्ति वा प्रत्ययः अस्ति वा इति विचारः न क्रियते. साधारणजनानां तादृशबोध एव नास्ति. प्रकृतिप्रत्ययबोधः नास्ति. कर्मकारक कर्तृकारकादीनां बोधः नास्ति. एवं च वाक्याद् एक एव बोधः जायते. वाक्याद् एक एव बोधः जायते. अतः उच्यते साधारणलोके वाक्यादेव अर्थबोधः. वाक्यस्यैव अर्थबोधकत्वं, वाक्यस्यैव अर्थबोधकत्वं, वाक्यादेव अर्थबोधः जायते इति. किञ्च वाक्यस्यैव अर्थसमाप्त्यत्वम्, अर्थपरिसमाप्तिः वाक्यादेव भवति. वाक्यादेव अर्थपरिसमाप्तिः भवति. कदाचित् केवलं पदमेव प्रयुज्यते. खडः इति कश्चित् प्रयुनक्ति. खडः, तत्र अपरस्य बोधः भवति. खडः, खडः अयं वस्तु, कब्बुग्रीवादिमान् वस्तु खडः इति. परन्तु तत्र जिज्ञासा जायते. खडः किं, कीदृशः इत्यादि. अस्माभिरुच्यते देवदत्तः इत्युच्यते. तत्र स्पष्टं भवति. देवदत्तः इत्युच्यते. देवदत्तशब्दस्य ज्ञानमस्ति. देवदत्तः कश्चन पुरुषः देवदत्तः. परन्तु तत्र जिज्ञासा जायते. किं करोति? गच्छति. देवदत्तः गच्छति. देवदत्तः गच्छति इति वाक्ये श्रुते आकाङ्क्षा शान्तिः, आकाङ्क्षा शान्त्या च अर्थपूर्तिः भवति. अर्थपरिसमाप्तिः भवति. अर्थपरिसमाप्तिः, अर्थपूर्तिः, अर्थः सम्पूर्णः भवति, सम्पूर्णः भवति. तद्वदेव पचति इत्युच्यते. पचति, पचति. कः इति जिज्ञासा तत्र जायते. तदा कः इति जिज्ञासायां देवदत्तः इति अन्वयति. देवदत्तः पचति. तदानीं नास्ति आकाङ्क्षा. तथापि आकाङ्क्षा स्यात्. तथापि एकं वाक्यं भवति. देवदत्तः पचति इति. केन पचति, कस्मिन् पचति इत्यादि आकाङ्क्षा अस्तु. तथापि वाक्यं सम्पूर्णं भवति. देवदत्तः पचति इत्युक्तौ
अर्थः अर्थपरिसमाप्तिः भवति, अर्थः परिपूर्णं भवति। एवं च वाक्यस्यैव साधारणानां वाक्यस्यैव अर्थबोधकत्वं, पुनः वाक्येनैव अर्थपरिसमाप्तिः भवति। तत्र वाक्येनैव अर्थपरिसमाप्तिः भवति इत्यत्र न्यायभाष्यं प्रमाणत्वेन स्वीक्रियते। तदा न्यायभाष्यकारः पदसमूहो वाक्यम् अर्थसमाप्तौ इति। तदा न्यायभाष्यकारः पदसमूहो वाक्यम् अर्थसमाप्तौ इति। तत्र समर्थ इति शेषः इत्यपि उच्यते, समर्थ इति शेषः। अस्तु, पदसमूहो वाक्यं प्रथमं तावत् नैयायिकैः किमुच्यते इति तस्य अर्थः उच्यते। पदसमूहो वाक्यं, पदसमूहः वाक्यम् इत्युक्तौ यद्यपि अस्माकं न सिद्धान्तः तथापि तस्य अर्थः उच्यते। सुप्तिगन्धजयं वाक्यम् इत्यपि उच्यते। तदा पदसमूहो वाक्यम् इत्युक्तौ सुबन्धं पदं भवति, तिङन्तं च पदं भवति। तत्र कीदृशः पदसमूहः इति चेत् सुबन्धसमूहः, सुबन्धतिङन्तसमूहः, तिङन्तसमूहश्च वाक्यं भवति इति उच्यते। सुबन्धसमूहः वाक्यं भवति। सुबन्धसमूहः कथं वाक्यं भवति? पक्तवान् देवदत्तः, देवदत्तः पक्तवान्, पक्तवान् इति कृदन्तं, तस्य प्रातिपदिकसंज्ञायां सुबि पक्तवान् इति रूपं, देवदत्तः इत्यपि सुबन्धं। तथा च पक्तवान् देवदत्तः, गतवान् देवदत्तः, पक्वम् ओदनम्। अत्र सर्वत्रापि किं भवति? सुबन्धसमूहः, सुबन्धतिङन्तसमूहः परिचितमेव। देवदत्तः गच्छति, देवदत्तः अन्नं पचति इत्यादि सुबन्धतिङन्तसमूहः। तिङन्तसमूहः, सुबन्धं विना वाक्यमस्ति वा? तिङन्तसमूहः कथं भवति इति चेत् तत्र तिङन्तसमूहोऽपि अस्ति। यथा सुबन्धः तिङन्तस्य विशेषणं तद्वत् तिङन्तोऽपि तिङन्तस्य विशेषणम् इत्युक्तं भर्तृहरेण। यथा सुबन्धं तिङन्तस्य विशेषणं भवति, करोति, पचति, कः पचति, देवदत्तः पचति इति सुबन्धं तिङन्तस्य विशेषणं भवति, तद्वत् तिङन्तमपि तिङन्तस्य विशेषणं भवति। तत्र उदाहरणमुक्तं पचति भवति इति। पचति भवति, तत्र पाकक्रिया भवनक्रियायाः विशेषणम् इत्युक्तं। पाकक्रिया भवनक्रियायाः विशेषणं। तथा च पाकक्रिया भवति इति कस्य अर्थः? पचति भवति इत्यस्य अर्थः भवति। अस्तु, किं भवति? पाकक्रिया भवति। पाकक्रिया भवति इति वक्तव्यं। तदर्थं तस्मिन् अर्थे कथं प्रयुज्यते? पचति भवति इति प्रयुज्यते। तथा च तिङन्तसमुदायोऽपि वाक्यं भवति। तथा सुबन्धसमुदायः, सुबन्धतिङन्तसमुदायः, तिङन्तसमुदायश्च वाक्यं भवति। तत्र एवं पदसमूहः वाक्यम् अर्थसमाप्तौ, अर्थसमाप्तौ इत्यत्र समर्थम् इति अन्वयते। समर्थम् इति अर्थ्याह्रियते। अर्थपर्यवसाने, अर्थनिर्णये, अर्थपरिसमाप्तौ समर्थम्। वाक्यम् अर्थपरिसमाप्तौ समर्थम् इत्येतावदेव अस्माकम् आवश्यकम्। पदसमूहो वाक्यम् इति वस्तुतः न आवश्यकम्। यदि आवश्यकं तर्हि वक्ष्यामि। अत्र पदसमूहो वाक्यम् इत्यस्तु, अर्थसमाप्तौ वाक्यं समर्थं भवति। वाक्यम् अर्थसमाप्तौ समर्थं भवति। वाक्यं विना अर्थसमाप्तिः न भवति। वाक्यं विना तत्र आकाङ्क्षाशान्तिः नास्ति। आकाङ्क्षाशान्तिं विना अर्थपरिसमाप्तिः नास्ति। तथा च आकाङ्क्षाशान्त्या अर्थपरिसमाप्त्यर्थं वाक्यमेव बोधकं भवति। एवञ्च किमुक्तं?
സാധാരണാനാം ജനാനാം ലൗകികാനാം വാക്യാദേവ അർത്ഥബോധः ഭവതി. വാക്യാദേവ അർത്ഥബോധः ഭവതി. വാക്യേനൈവ അർത്ഥസ്യ പരിപൂർണത ഭവതി. വാക്യേനൈവ ആകാംക്ഷാ ശാന്തിः ഭവതി. തേന അർത്ഥപരിസമാപ്തിः ഭവതി. അതः വാക്യസ്ഫോടസ്യൈവ മുഖ്യത്വം ഇതി. നാനു അത്ര ഉച്യത്തെ പദസമൂഹോ വാക്യമിതി ന അസ്മാകം സിദ്ധാന്തः ഇതി ചേത് പദസമൂഹോ വാക്യമിതി മാസ്തു. ഉത്തരഭാഗമേവ ഗൃഹ്യതാം. ഉത്തരഭാഗമേവ അസ്മാകം ആവശ്യകം. അഥവാ പൂർവഭാഗമപി ആവശ്യകമിതി വക്തും ശക്യത്തെ. കുതः യദ്യപി വാക്യസ്ഫോടസ്യൈവ മുഖ്യത്വം പ്രതിപാദ്യത്തെ തഥാപി തദനന്തരം കൽപ്പനയാ വാക്യേ പദാനി പ്രവിഭജ്യന്തെ. പദേഷു ച പ്രകൃതിപ്രത്യയാः ഉച്യന്തെ. കൽപ്പനയാ ഉച്യന്തെ ഇതി വക്ഷ്യത്തെ. യദ്യപി വസ്തുതः നാസ്തി തർഹി പദേന വർണ്ണാ വിദ്യന്തെ വർണ്ണേഷു അവയവാ ന ച വാക്യാത് പദാനാമത്യന്തം പ്രവിവേകോ ന കശ്ചന ഇതി പൂർവമുക്തം. പദേഷു വർണ്ണേഷു അവയവ പദേഷു വർണ്ണാः വർണ്ണേഷു അവയവാः വാക്യേഷു പദാനി ന വർത്തന്തെ ഇതി പൂർവമുക്തം. വസ്തുതः ന വർത്തന്തെ. തഥാപി കൽപ്പനയാ ശാസ്ത്രകാരകൽപ്പനയാ തത്ര വാക്യേഷു പദാനി വർത്തന്തെ. അതः പദസമൂഹോ വാക്യം ഇതി യദ്യപി അത്ര ഉച്യത്തെ തഥാപി ദോഷः നാസ്തി. യദ്യപി സിദ്ധാന്തേ വാക്യപദാനി ന സന്തി തഥാപി കൽപ്പനയാ വാക്യപദാനി സന്തി ഇത്യതः തദപി അസ്തു ഇതി ന്യായഭാഷ്യകാരവചനം. ന്യായഭാഷ്യകാരവചനം തത്ര പ്രമാണം വാക്യസ്ഫോടസ്യൈവ മുഖ്യത്വം ഇത്യത്ര വാക്യേനൈവ അർത്ഥപരിസമാപ്തിः ഇത്യത്ര ഭാഷ്യകാരവചനം ന്യായഭാഷ്യകാരവചനമപി പ്രമാണം ഭവതി ഇതി. एवम् इदानीं किमुक्तम् अष्टौ स्फोटाः वर्तन्ते. प्रथमं त्रिविधः स्फोटः वर्णपदवाक्यभेदेन. तदनन्तरं त्रयाणामपि भेदद्वयं वर्तते. जातिस्फोटः व्यक्तिस्फोटः इति. तदनन्तरम् अखण्डपदस्फोटः अखण्डस्फोटः अखण्डवाक्यस्फोटः इति. सङ्कलनया अष्टौ भेदाः स्फोटस्य अष्टौ भेदाः इत्युक्तम्. एवम् अष्टसु भेदेषु वाक्यस्फोटस्यैव तदपि अखण्डवाक्यस्फोटस्यैव प्राधान्यं. तस्यैव लोके अर्थबोधकत्वात्. लोके व्यवहारादेव अर्थबोधः. व्यवहाराद् अर्थबोधश्च वाक्यादेव जायते. एवं लोके अर्थबोधकत्वात् तेनैव आकाङ्क्षाशान्त्या अर्थस्य सम्पूर्णत्वात् च वाक्यस्फोटस्यैव मुख्यत्वम् इत्युक्तम्.